मौनी अमावास्याः गंगास्नानस्य पुण्यम्। अस्माकं भारतवर्षे आर्याः जनाः बहूनि पर्वाणि मनन्ते। तेषु मौनी अमावास्या एका वर्तते। धर्मग्रन्थानुसारं चन्द्रमसः षोडशकलाम् अमा इति कथ्यते। चन्द्रमण्डलस्य अमा नामके महाकृष्णवर्णे चन्द्रमसः षोडशकलात्मिका शक्तिः निहितमस्ति। शास्त्रेषु अमावास्याः अनेकानि नामानि सन्ति। तेषु दर्शः, अमावास्या, सूर्यचन्द्रसंगमः, पंचदशी, अमावसी, अमावासी, अमामासी इत्यादि च। अमावास्यायां तिथौ चन्द्र अदृश्यः वर्तते। चन्द्रस्य उदयास्तः नास्ति, अतः तां तिथिम् अमावास्येति कथ्यते। अमावास्या द्विधौ स्तः, प्रथमा कुः, द्वितीया शनिवाली च। एकैव मासे अमावास्या एकधा वर्तते। अमावास्या तिथेः स्वामी पितृदेवाः सन्ति इति शास्त्रेषु विदितः। अमावास्या सूर्यचन्द्रयोः मिलनकालः अस्ति। अस्मिन् दिने एकैव राशौ सूर्यचन्द्रौ उभयौ स्तः। व्यासवचनानुसारं दृष्टचन्द्रा शनिवाली, नष्टचन्द्रा कुः स्मृताः। ऋषि प्रचेतस वचनात् तिथि क्षये शनिवाली, तिथि वृद्धौ कुः स्मृता, साम्येऽपि च कुः ज्ञेया वेद वेदांग वेदिभिः। जावाली मतेन अहिताग्ने शनिवाली, निरज्ञादे कुहुर्मता। जावाली मतेन आहिताग्नेः शनिवाली, निरज्ञादे कुहुर्मता। एवमेव धर्मशास्त्रवचनात् अस्मिन् वर्षे माघमासस्य मौनी अमावास्यां तिथि क्षयात् शनिवाली अमावास्या इति ज्ञायते। ज्योतिषशास्त्रानुसारं सर्वासु अमावास्यासु मौनी अमावास्या सर्वश्रेष्ठा भवति। अस्मिन् दिने मौनव्रतस्य पालने अत्यन्तं महत्त्वमस्तीति शास्त्रैः परिगीयते। सनातनीय पंचांगानुसारं ऐषमवर्षे माघमासे कृष्णपक्षे अमायां तिथौ तथा आंग्लपञ्चांगानुसारं जनवरी मासस्य 29 दिनाङ्के मौनी अमावास्या भविष्यति। अस्मिन् दिने गंगानद्यां संगमे अथवा अन्यासु कासु नदीषु समुद्रेषु महासमुद्रेषु च वा पुण्यार्जनाय स्नाय्यात्। अस्मिन् दिवसे मौनव्रतावलम्बनं कृत्वा यावतीयानि स्नानदानजपहोमादीनि पुण्यकर्माणि कर्तव्यम्। दिवसेऽत्र पूर्वजेभ्यः पितृभ्यः आशीर्वादः प्राप्तये पितॄणां तर्पणपिण्डदानादीनि पुण्यकर्माणि विधातव्यानि। पितृदोषः शान्त्यर्थं त्रिपिण्ड्यादीनि श्राद्धकर्माणि कुर्यात्। दिवसमेतत् दानयज्ञादि पुण्यकर्मणां कृते सुखसमृद्धि विवर्धति। अमायां हरिहरदेव्यादीनां पूजने अत्यन्तं कल्याणकरं भवति। अस्मिन् वर्षे माघमासे प्रयागराजतीर्थे त्रिवेण्यां संगमे महाकुम्भमेलायाः आयोजनं भवति। अस्मिन् अवसरे मौनी अमावास्यायाः महत्त्वम् अतीव प्रशस्तोऽस्ति। दिवसेऽत्र मौनी अमायां सिद्धयोगः वर्तते। सिद्धयोगे कृतानां पुण्यकर्मणां सिद्धिर्भवति। अस्मिन् दिने मौनं भूत्वा स्नानं कृते सहस्रगोदानफलम् आप्नोति। अश्वत्थवृक्षस्य, तुलसीवृक्षस्य च अष्टोत्तरशतप्रदक्षिणा कृते पुत्रायुर्वृद्धिः तथा दरिद्र निवारणं च करोति। सलक्ष्म्याः भगवतो विष्णोः पूजा विधीयते। मौनं भूत्वा स्नानं कृते शरीरात्मनश्च शुद्धिर्भवति। पवित्रग्रन्थाध्ययने दिव्यज्ञानस्य प्राप्तिर्भवति। अस्मिन् दिने वाञ्छितेभ्यः दानं दातव्यम्। दिवसेऽत्र मौनिनः पुरुषार्थ चतुष्टयादीनां प्राप्तिर्भवति। पद्मपुराणोक्तवचनात् दुःखदारिद्र्यनाशाय श्रीविष्णोतोषणाय च प्रातः स्नानं करोम्यद्य माघे पापविनाशनम्। मकरस्ते रवौ माघे गोविन्दाच्युतमाधव स्नानेनानेन मे देव यथोक्तफलदो भव। इमं मन्त्रं समुच्चार्य स्नायान्मौनं समन्वितः। विष्णुवचनानुसारम् अमावास्यातः पौर्णमासीतः वा प्रारभ्य 30 दिवसपर्यन्तं सतिलेन जलेन तीर्थेषु मौनः समन्वितः स्नायात्। अर्थात्
पौष अमावास्यातः आरभ्य माघ मौनी अमावास्यां यावत् अथवा पौष पौर्णमासीतः आरभ्य माघस्य पौर्णमासी पर्यन्तम् अथवा मकर संक्रांतितः आरभ्य कुंभ संक्रांतिं यावत् 30 दिवसपर्यन्तं मौनं भूत्वा स्नायात्। मौनी अमावास्यां प्रयागस्नाने असम्भवे काश्यामेव गंगायां स्नानं कृते दशाश्वमेधजनितं फलं तेषां भवेत् इति ध्रुवं शास्त्रोक्तिः। इदं च स्नानं प्रशस्तं यथा पद्मपुराणे काश्याः शतगुणं प्रोक्तं गंगा यमुना संगमे सहस्रगुणिता सापि भवेत् पश्चिमवाहिनी पश्चिमाभिमुखी गंगा कालिन्द्या सह संगता हन्ति कल्पकृतं पापं सा माघे नृपदल्लभा। माघमासे विशेषेण मौनी अमावास्यां तिलस्य महत्त्वं यथा तिलस्नायी तिलाद्वर्ती तिलहोमी तिलोदकी तिलभुक् तिलदाताश्च षट्तिला पापनाशनः। माघ अमावास्यां प्रति विशेषोक्ति यथा स्कन्दपुराणानुसारं माघमायां व्यतिपाते आदित्ये विष्णुदैवते अर्धोदयं तदित्याहुः सहस्रार्कग्रहैः समम्। तत्रैव च माघमासे कृष्णपक्षे पंचदश्यां रवेर्दिने वैष्णवेन तु ऋक्षेण व्यतिपाते सुदुर्लभे अस्मिन् दिने मौनव्रत कृते प्राशस्त्यम्। महाभारतेऽपि अमार्कपात् श्रवणैर्युक्तो चेतचेत् पौषमास माघयोः अमार्कपात् श्रवणैर्युक्तो चेत् पौषमाघयोः अर्धोदयशभिज्ञेयः कोटिसूर्यग्रहैः समाः। अर्थात महाभारतानुसारं यदा रविवासरे व्यतिपात योगे संयुक्ते श्रवण नक्षत्रे माघमासस्य पौषमासस्य च अमावास्या भवति चेत् तदा तत् अर्धोदयः भवति यत् कोटिसूर्यग्रह समापुण्यतिथिं भवति। एतादृशे दुर्लभे दिवसे तिथौ च व्रतादिकं कुर्यात्। ग्रह नक्षत्र राशि तिथिवारादीनां संयोगात् गंगाजलः सामान्यजलश्च अमृततुल्य जायते। अस्मिन् दिने गंगायाम् अथवा सामान्यजले च स्नानं कृते विशेषः पुण्यप्राप्तिर्भवति तथा पापान्निवृत्ति दीर्घायु आरोग्यता भुक्तिमुक्तिश्च विन्दति। मौनी अमावास्यां ग्रह नक्षत्राणां दुर्लभ संयोगात् मानवेभ्यः कल्याणकारी भवति। पौराणिक वचनानुसारं मौनी अमावास्यायां प्रयाग संगमे स्नानार्थं त्रिदेवाः सहिताः देवतापि सर्वपरिवर्तयित्वा आगच्छन्ति। अतः अस्मिन् दिने गंगा स्नानस्य विशेष महत्त्वं वर्तते। कार्तिक वैशाख मास समः माघ मासश्चापि पुण्यदः अस्ति। महात्म्य अनेन कुटीनिर्माणं कृत्वा गंगातटे यावन् माघमासं कल्पवासं भक्ताः कुर्वन्ति। मौनी अमावास्यां सूर्योदयात् प्रागेव ब्रह्ममुहूर्तादेव मौनव्रतं धृत्वा आगामि परदिवसस्य सूर्योदयपर्यन्तं तिष्ठति। ततः परं नित्यक्रियातः निवृत्तं भूत्वा मौनव्रतं त्यजन्ति। एवमेव कृते अनन्तगुणफलप्राप्नोतीति शास्त्रोक्ति वर्तते। यदि मौनव्रते अक्षमः तदा अस्मिन् दिने कटुक्तिं न वक्तव्यम् इति शास्त्रनिर्देशोऽस्ति। अस्मिन् दिने गंगास्नायात् अनन्तरं मौनी भूत्वा पूजा तर्पण श्राद्ध जप तप होम दान यज्ञादि पुण्यकर्मणां सम्पादयितव्यम्। निषेध कर्मम् वर्ष अयन ऋतु मास पक्ष तिथि तथा दिवसानुसारम् उत्तरायणे शुक्लपक्षे दिव्यात्मनाम् अनुकूलशक्तयः सक्रियाः सन्ति तथा दक्षिणायने कृष्णपक्षे दुष्टात्मनाम् प्रतिकूलशक्तयः सक्रियाः सन्ति। तदा मनुष्येषु दुष्टाः प्रवृत्तयः सक्रियाः सन्ति। अतः उपरोक्त महत्वपूर्ण दिवसे व्यक्तेः मनः धर्ममार्गे प्रवर्तयति। अमावास्यां भूत प्रेत पितृ पिशाच निशाचर जीवजन्तवः तथा दैत्यादीनां प्रतिकूलशक्तयः सक्रियाः उन्मुक्ताश्च सन्ति। अस्य दिवसस्य प्रकृतिं ज्ञात्वा सावधानं वर्तितव्यम्। अस्मिन् दिवसे किमपि तामसिकवस्तूनां न सेवनीयम्। दुर्व्यसनेभ्यः प्रमादितव्यम्। मा नृतं ब्रूयात्
विदुषां मतं यत् प्रतिपदा षष्ठी अष्टमी चतुर्दशी अमावास्यादि तिथिषु पवित्राचरणं कुर्यात् अनेनैव कल्याणं भवति। मौनी अमावास्यायां मौनव्रतस्य फलम्। मौनी अमावास्यायां मौनव्रतकृते मनः शान्तं नियन्त्रितं तथा एककेन्द्रितं भवति। अस्मिन् दिवसे चन्द्रोदयः नास्ति। एतत् कारणात् मनः अशान्तः भवति। चन्द्रः मनःकारकः ग्रहः अस्ति। अतः चन्द्रोदयाभावात् अमावास्यां मौनव्रत कृते वाणी मनसोः शुद्धिर्भवति, आत्मनोऽपि शुद्धि भूत्वा मोक्षप्राप्तिश्च जायते। अतः मौनी अमावास्यायां मौनी भूत्वा गंगास्नानादि पुण्यकर्मणां कृते महति सिद्धिमाप्नोति।